प्रातरश्विना। प्रातर्भगम् भूषणम् ब्रह्मणस्पतिम् प्रातः सोममदरुद्रगुम् हुवेम। प्रातर्जितम् भगमुग्रगम् हुवेम वयम् पुत्रमतिधैर्यो विधत्ता। आद्रश्चिद्यम् मन्यमानस्तुरश्चिद्राज चिद्यम् भगम् भक्षीत्याह। भगप्रणेतर्भगसत्यराधो भगे माम् धियमुदवततन्नः। भगप्रणो जनय गोभिरस्वैर्भगप्रणभिर्नृमन्दस्याम। उतेदानीम् भगवन्तस्यामोत प्रभित्व उत मध्ये अह्नाम्। उतोदितामघवन् सूर्यस्य वयम् देवानागुम् सुमतो स्याम। भग एव भगवागुम् अस्तु देवा तेन वयम् भगवन्तस्याम। तन्त्वा भग सर्वयुज्यो हवेमिसनो भगवायतनवान् भवति। ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात्। ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही चैव चेन्द्राणी चामुण्डा सप्तमातृका। प्रातरग्निम् प्रातरिन्द्रगम् हवामहे प्रातर्मित्र वरुणा प्रातरश्विना। प्रातर्भगम् भूषणम् ब्रह्मणस्पतिम् प्रातः सोममदरुद्रगम् हुवेम। प्रातर्जितम् भगमुग्रगम् हुवेम वयम् पुत्रमतिधैर्यो विधत्ता। आद्रश्चिद्यम् मन्यमानस्तुरश्चिद्राज चिद्यम् भगम् भक्षीत्याह। भगप्रणेतर्भगसत्यराधो भगे माम् धियमुदवततन्नः। भगप्रणो जनय गोभिरस्वैर्भगप्रणभिर्नृमन्दस्याम। उतेदानीम् भगवन्तस्यामोत प्रभित्व उत मध्ये अह्नाम्। उतोदितामघवन् सूर्यस्य वयम् देवानागुम् सुमतो स्याम। भग एव भगवागुम् अस्तु देवा तेन वयम् भगवन्तस्याम। तन्त्वा भग सर्वयुज्यो हवेमिसनो भगवायतनवान् भवति। ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात्। ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही चैव चेन्द्राणी चामुण्डा सप्तमातृका। प्रातरग्निम् प्रातरिन्द्रगम् हवामहे प्रातर्मित्र वरुणा प्रातरश्विना। प्रातर्भगम् भूषणम् ब्रह्मणस्पतिम् प्रातः सोममदरुद्रगम् हुवेम। प्रातर्जितम् प्रणेता भवेह समध्वरायोषसो नमन्द दधिक्रावेव सुजरे पदाय। अर्वाचेणम् वसुमिदम् भगन्नो रथमिवाश्वावाजिन आवहन्तो। अश्वावतेर्गोमतेर्न भुषासो वीरवते सदमच्छन्तु भद्राः। घृतम् दुहाना विश्वतः प्रवेण यूयम् पादस्वस्तिभिः सदा नः। यो मा आग्ने भागिनगम् सन्त अथा भागम् जिगीर्षत्। अभागमग्ने तङ्गुरु मामग्ने भागिनम् गुरु। महाकाली महालक्ष्मी महासरस्वती मात्रे नमः। शरणारविन्दयोः वेदोक्तसुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि।